नमो नमः। मातृप्रेम गंगायाः तस्याः निर्मलायाः धारायाः सदृशं वर्तते, या विना किमपि प्रतिबन्धं निरन्तरं वहति। स्मृतिपटलात् अद्य वयम् एकां तादृशी गाथाम् आनीतवन्तः, यत्र स्वस्य विसर्जनं भवति केवलं निस्वार्थः अनुरागः एव शेषः तिष्ठति। आगच्छन्तु, गंगायाः एतैः पावनैः दर्शनैः सह अहं भवद्भ्यः सुप्रसिद्धलेखकस्य राजेश चन्द्रानी मदनलाल जैन महोदयस्य लेखन्या प्रसूताम् एकां मर्मस्पर्शिणी गाथा श्रावयामि। मम जन्नी सा मां कियत् अधिकं स्नेहति। दिनांक 19 दिसंबर 2019, यदा माता अस्मिन् संसारे आसीत्, प्रारम्भात् एव आरम्भः उचितः भविष्यति। यदा अहम् अबोधतायाः बुद्धिमत्ता प्रति अग्रसरः अभवम्, तदा मया स्वगृहं पूर्णं समृद्धं च दृष्टम्। तस्मिन् समृद्धे परिवारे मम कृते मातुः सामीप्य, तस्याः वात्सल्यं च सर्वाधिकं प्रियम् आसीत्। गृहे भ्रातरः भगिन्यः च आसन्। मम माता च बालकः, परिवारः, समाजः, धर्मः इति दायित्वानाम् अपेक्षितं सन्तुलनं साध्यति स्म। एतेषां सर्वेषां मध्ये तस्याः कृते स्वस्य निमित्तं समयः अतीव न्यूनः आसीत्। यदा अहं किञ्चित् वयसा वृद्धा अभवम्, तदा मया अनुभूतं यत् सा अन्येभ्यः सर्वेभ्यः अतीव सरला शान्तचित्ता च आसीत्। मया सा कदापि क्रुद्धा वा खिन्ना वा न दृष्टा। कदाचित् तस्मिन् काले एषा एव प्रतिमातां गृहिणी च सहजा विशेषता भवति स्म। कालान्तरे यदा मम बुद्धिः अधिका स्पष्टा अभवत्, तदा मया तस्याम् एका तादृशी विशेषता दृष्टा या मया अन्येषु बान्धवेषु न दृष्टा। सा आसीत् तस्याः निःशर्त जीवनशैली। सा गृहपरिवारस्य, प्रतिवेशिनां, समाजस्य च सर्वाः शर्ताः स्वीकृतवती, किन्तु अन्येषां कृते तस्याः स्वकीया कापि शर्तः नासीत्। अद्य यदा मया जगत् दृष्टं परीक्षितं च, तदा अवगम्यते यत् तादृशी निर्लिप्तता विरलः एव दृश्यते। स्वस्य अस्तित्वम् अन्येषाम् अस्तित्वे पूर्णतया विलीनीकरणं न कोऽपि सरलः क्रीडा। सा अपि केषाञ्चित् अवसराणां कृते न, अपितु सम्पूर्णजीवनस्य कृते। निश्चितमेव सा तेषु विशिष्ट व्यक्तिषु अन्यतमा आसीत् ये मानवीयाः अपवादाः कथ्यन्ते। तस्याः एतस्मिन् अखण्डे सारले निःशर्तजीवने च मया कदाचित् केचन सुखदाः अपवादक्षणाः अपि दृष्टाः, ये विशेषतः तस्याः पितृगृहस्य प्रवासकाले भवन्ति स्म। ललितपुरं तस्याः पितृगृहम्। तस्याः पिता ज्येष्ठभ्राता च तस्याः 8 वर्षीयवयः पर्यन्तमेव सा आस्ताम्। तदा मातामह्याः मातुः च जीवनयापनम् अस्माकं मातृश्वश्रपत्युः परिवारेण सह अभवत्। बाल्ये यदा वयं तत्र मातामही, मौसा मौसी महोदय च मिलितवन्तः, तदा ज्ञातं भवति स्म यत् मातुः अन्तः एते संस्काराः कुतः आगताः। ललितपुरे स्थितायाः मातुः स्वरे व्यवहारे च एकः अधिकारबोधः प्रकटः भवति स्म। तत्र अद्य अपि अस्माकं मातृश्वश्रपुत्राणां पुत्रिणः च परिवाराः निवसन्ति, ये परिस्थित्याः साधारणाः किन्तु विचाराः अतीव महान्तः सन्ति। ते मातरं सर्वदा हृदयेन आदरं स्नेहः च दत्तवन्तः। मम एतत् दृष्ट्वा प्रसन्नता भवति स्म यत् मातुः जीवने स्वस्य कृते याः काश्चित् अल्पशर्ताः इच्छाः वा आसन्, ताः ललितपुरस्य तासु वीथिषु स्वकीयानां मध्ये पूर्णाः अभवन्। अहं पुनः स्वस्य मातुः च चर्चायां आगच्छामि। धार्मिक संस्कारेषु पालिता वर्धिता च माता अस्माकं चतुर्णां भ्रातृभगिनीनां कृते एताम् अपेक्षां रक्षति स्म यत् वयं पाठशालां गत्वा धर्मं जानीमः पाठांश्च कण्ठस्थं कुर्याम। मम भ्रातरः भगिन्यः च एतस्यां कसौट्यां सिद्धाः अभवन्, किन्तु मम रुचिः पठने न्यूना आसीत्। अनन्तरम् अहम् अभियन्त्रिकी शिक्षायाः वृत्तेः च कारणेन बहिः एव स्थितवान्। एवं धार्मिक क्रियाकलापेषु अहं प्रारम्भे एव यथा पश्चात् अभवम्, मम तादृशं पश्चात्तापम् आजीवनं तथैव स्थितम्। 5 वर्षेभ्यः पूर्वं पितुः छत्रछाया अस्माकं मस्तकात् अपसारिता अभवत्, ततः परं माता निरन्तरं दुर्बला अभवत्।
सा गतवर्षद्वयात् सन्धिवात कारणेन शय्यायाम् अस्ति। लघुभ्रातुः परिवारः तस्याः यथोचितं सेवा करोति। तस्याः शरीरम् अधुना केवलं 25-30 किलोमीटरन् अवशिष्टन्, किन्तु एतस्याः विपरीतस्थितौ अपि तस्याः नैसर्गिकगुणाः अडिगाः सन्ति। सा अधुना केवलं एकवारमेव आहारं गृह्णाति, सम्पूर्णं ध्यानं च मोक्षमार्गं प्रति केन्द्रितं करोति। शारीरिकशिथिलतायाम् अपि सा मानसिकरूपेण पूर्णतया सक्रिया अस्ति। जीवनभरं यत् पठितं चिन्तितं च ते सर्वे पाठाः अद्यापि तस्याः कण्ठस्थाः सन्ति। तस्याः संसारः अधुना एकस्मिन् प्रकोष्ठे सीमितः जातः, परं तत्रापि तस्याः कापि शर्तः नास्ति। अधुना सांसारिकविषयाः तस्याः कृते व्यर्थाः प्रतीयन्ते। सा प्रायः एकमेव वाक्यं वदति, सर्वैः क्षमा, सर्वेभ्यः क्षमा। अर्थात् येभ्यः तस्याः किमपि कष्टं जातं तेभ्यः सा क्षमा याचते। ये च अज्ञानेन तस्य कष्टं दत्तवन्तः तान् सा सहजतया क्षमते। मम ज्येष्ठा भगिनी किरण एतत् सत्यं ज्ञातवती अस्ति। सा प्रतिदिनं दूरभाषेण मात्रे धार्मिक पाठान् श्रावयति। माता तत् सर्वं स्मरति, तथापि सा भावविभोरा भूत्वा शृणोति। यथा अहम् उक्तवान्, धार्मिकदृष्ट्या अहं तस्याः पिछड़ा हुआ पुत्रः अस्मि। दूरे स्थितः कारणेन अहं तस्य प्रत्यक्षतः किमपि विशेषं कर्तुं न शक्नोमि। मासद्वयात् पूर्वं मनसि विचारः आगतः यत् यदि अहं पिता धार्मिकपाठान् श्रावयामि तर्हि तस्याः प्रसन्नता वर्धिष्यते। ततः प्रभृति प्रतिविरामदिने अहं 1 घण्टा यावत् दूरभाषेण धार्मिकपाठान् श्रावयामि। सा सोत्कण्ठं मम दूरभाषस्य प्रतीक्षा करोति। संवादकाले च मां विभिन्नान् पाठान् श्रावयतु आग्रहे करोति। गतसप्ताहद्वयात् सा मत्तः भक्तामर स्तोत्रं श्रोतुं इच्छति। एतस्य स्तोत्रस्य 48 संस्कृतश्लोकानां शुद्धमुच्चारणं मम कृते एका कठिना चुनौती अस्ति। तस्याः एतत् सर्वं कण्ठस्थं वर्तते, तथापि मत्तः श्रवणं तस्य अतीव सुखं ददाति। सप्ताहे एकवारं 1 घण्टा यावत् एतत् कर्तुं कस्यचित् कृते भासते यत् मम जननी मत्तः कियत् अल्पम् इच्छति, किन्तु वास्तवतः सा जानाति, अहं वा जानामि यत् सा मत्तः कियत् विशालम् इच्छति। सत्यं तु एतत् यत् मम माता मत्तः मम सद्गते मोक्षमार्गे चलितुम् अपेक्षते। एतस्मिन् मार्गे चलनं कियत् विशालं कार्य, तस्य सिद्धिश्च कियत् दुष्करा इति ज्ञानिनः एव जानन्ति। तस्याः जीवने एकः अद्भुतः संगमः दृश्यते। लौकिकदृष्ट्या तस्याः जीवनं एता पंक्ति चरितार्थं करोति। स्वार्थाय जीवति चेत् किं जीवन, परोपकाराय जीवति चेत् तत् जीवन। किन्तु एतस्य समानान्तरं तस्याः अन्तः स्वहितस्य महती भावना अपि विद्यमाना आसीत्, येन सा जन्म-मरण-बन्धनात् मुक्ता भवितुं शक्नोति। सा अस्मान् अनन्तरं मम 2 पुत्र्यौ अपि बाल्यकालादेव सदाचारस्य शिक्षां दत्तवती। तस्याः छत्रछायायां द्वयोः स्नुषयोः व्यक्तित्वमपि निखरितम्। सा सर्वेषां पौत्राणां प्रेरणास्रोतः आसीत्। सा सर्वदा कथयति स्म, दोषस्य चर्चया अपि दोषः प्रसार्यते। अतः दोषस्य उल्लेखं न कृत्वा केवलं गुणेषु चर्चा कृत्वा एव दोषः दूरीकर्तुं शक्यते। एतस्मिन् सन्दर्भे मम ज्येष्ठा भगिनी किरण मातुः स्वभावं स्मरन्ती भावपूर्णशब्दैः कथयति। माता पर अर्थात् अन्येषां पञ्चायततः सर्वदा दूरे आसीत्। अस्मान् अपि एतामेव शिक्षां दत्तवती यत् मदीयत्वदीये इत्यत्र किमपि नास्ति। एषा एव शिक्षा अस्माकं कृते सा बहुमूल्या पूंजी वर्तते, येन अस्माकं समाजे आदरः प्राप्यते। वयं मिलने विश्वासं कुर्मः, कदापि कस्यापि मध्ये वैमनस्यस्य कारणं न भवामः। माता अस्मान् लौकिकशिक्षया सह धार्मिक संस्कारान् अतएव दत्तवती, येन वयं स्वस्य आत्मनः कल्याणं कृत्वा जन्ममरणस्य दुःखेभ्यः मुक्ताः भवितुं शक्नुयाम। वयम् अत्यन्तं भाग्यशालिनः स्मः यत् अस्माभिः तस्याः साथः प्राप्तः। वयं सर्वदा तस्याः उपकाराणां ऋणी भविष्यामः। दिनाङ्कः
26 अप्रैल 2022। तस्य स्वबालकेभ्यः भौतिकरूपेण किमपि न आवश्यकम् आसीत्। सा केवलं एतत् इच्छति स्म यत् वयं धार्मिकरुचे धार्यं सत्यस्य ज्ञानं च प्राप्नुयाम्। तस्याः एषः मोहः तीर्थङ्कराणां तस्याः करुणायाः सदृशः आसीत् या सर्वेषां जीवानां कल्याणाय प्रेरणा ददाति। 26 अप्रैल 2020 तमे वर्षे मातुः महाप्रयाणात् परं कोरोना कालस्य कठिन समयः आसीत्। मन्दिराणि पिहितानि आसन्। ततः एव वयं भ्रातरः भगिन्यः परिवारश्च व्हाट्सएप कॉल माध्यमेन प्रतिदिनं 1 घण्टा यावत् सामूहिक धार्मिक पाठस्य परम्परा कृतवन्तः, या अद्यापि प्रचलति। वयम् आत्मकल्याणं कर्तुं शक्ष्यामः न वा, एतत् अस्माकं कर्मसु निर्भरं वर्तते। किन्तु एषः 1 घण्टात्मकः पाठः वयं स्वस्य मुक्तेः स्थाने मातुः तस्याः अन्तिमाय भावनाय समर्पितं कुर्मः, या सा अस्माकं कृते रक्षितवती आसीत्। एतस्य क्रमस्य निरन्तरता मम ज्येष्ठा भगिनी किरण, लघ्वी भगिनी शोभा, मम पत्नी रचना च निश्चितं कुर्वन्ति। अद्य मातुः स्मृतिः नमस्कृत्य अद्य योजिताभ्यः एताभ्यः पङ्क्तिभ्यः सह एता प्रस्तुति पुनः साझा करोमि। अधुना भवन्तः शृण्वन्तः आसन् राजेश महोदयस्य स्वमात्रं चन्द्रानी जैनं प्रति तत् शब्दार्घ्यं यत् तस्याः गमनात् परा अपि एका जीवन्त परम्परा रूपेण प्रचलति। मातुः सह अधिकारबोधः अन्तिम समये अपि स्वबालकानां कृते मोक्षमार्गस्य सा पवित्रा अभिलाषा अस्मान् चिन्तयितुं विवशं करोति यत् मातापित्रोः सत्यं प्रेम अस्माकम् आत्मना उन्नतो एव निहितम् अस्ति। अद्य माता भौतिकरूपेण अस्माकं मध्ये नास्ति, परं लेखकेन तस्य परिवारेण च क्रियमाणः सामूहिकः धार्मिकपाठः मातुः ताम् अन्तिमा भावना जीवन्तं रक्षितवान् अस्ति। वास्तवतः दोषस्य चर्चा न कृत्वा गुणं स्वीकरणमेव मात्रे सत्या श्रद्धाञ्जलिः अस्ति। अद्य एतत् साझा कुर्वन् हृदयं गुरु भवति यत् राजेश महोदयस्य लघ्वी भगिनी शोभा अपि 5 जनवरी 2026 दिनाङ्के अस्मिन् नश्वर संसारे त्यागं कृत्वा मातुः एव पथि अनन्तयात्रायां निर्गता अस्ति। तादृश्याः ममतामय्याः मातुः तस्य सुपुत्रे अपि एतस्याः प्रस्तुत्याः माध्यमेन वयं भावभीना श्रद्धाञ्जलिं समर्पयामः। अद्यतनङ्के एतावदेव। स्वप्रतिक्रिया मह्यम् अवश्यं दत्तु। धन्यवादः।